महागौरी चास्तमं नवम सिद्धिधात्री च नव दुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मनैव महात्मना अग्निनादह्यमानस्तु चतुर्मध्ये गतोरणे विषमे दुर्गमे चैव भयार्थास्तरणं गताः न देशां जायते किञ्चिदशुबन्धनसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि येस्तु भक्त्या सन्तानूनां तेषां वृत्तिप्रजायते ये त्वां सरन्ति देवेशी रक्तसेतान सञ्चयः प्रेतसंस्तात् चामुण्डा वाराही महिषासना ऐन्द्रीगजसमारूढा वैष्णवीकरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपा राधेवी ईश्वरी वृषवाहना
ब्राह्मी हंसदारूढ़ा सर्वाभरणभूषिता नित्येतामोतरस्तर्वा सर्वयोगसमन्विताः नानाभरणशोभाग्या नानारत्नोभिशोभिताः दृश्यन्ते रथारूढा देव्या क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं फलं समस्तलायुधं केटकं तो मरन्तेना परसम्पावतमेव च कुन्तायुधं त्रिशूलं च शारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाच्च धारयन्त्यायुधानीतं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्रायि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्रियमाज्ञेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणि प्रतीच्यां वारुणि रक्षेत् वायव्यां मृगवाहिनि उदीच्यां पातु कौमारी ईशान्यां चोलधारिणि ऊर्ध्वं गर्भाणि मे रक्षे ततस्तात् वैष्णवी तदा देवं दशदिशो रक्षे चामुण्डा जपवाहन जया मे जाग्रतः पातु विजयः पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता टिका मध्योदिनी रक्षेत् मा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवोर्यच्चे यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये जमगण्ठा च नासिके शङ्खिनी कक्षोर्मध्ये द्वात्रयोद्वारवासिनि सर्वमङ्गला कुलेश्वरी तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च गामिनी रक्षेत्क्षरम् भूतनागामिगामेघं दुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जंगे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्भयोर्नारसिंहीता पादपुष्टेत् तैजसी पादाङ्गुली च श्रीरक्षेत् पादास्थलवासिनी नकान्दंशाकराली च कैशां सेवोद्भगेशिनी रोमकूपेषु तौबेरी कथं वागीश्वरी तदा रक्तमध्यामसामांस नित्यमेधान्ति पार्वती अन्त्राणिकाल रात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मगोसे कपेतोडामनिस्तदा ज्वालामुखीनकेच्छालमवेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायं चित्रेश्वरी तदा अहंकारं मनोबुद्धिं रक्षेन्मे धर्मधारिणि प्राणापानौ तदा व्यानमदानस्य समानकं लज्जहस्तात् मे रक्षे प्राणं कल्याणशोभना रसे रूपे च सन्देश शब्दस्पर्शे च योगिनी तत्त्वं रजस्तमश्चैव रक्षेन्नारायणी तदा आयुरक्षत वाराही धर्मं रक्षत वैष्णवी एष कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षत चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षत भैरवी हन्तानं च पदा रक्षेत् मार्गं क्षेमकिली तदा राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता रक्षाहीनं तु यत्स्थानं वर्जितं गमते न तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनि पदमेकं न गच्छेत्तु यदच्चेतु ममात्मनः भवतोनावृतो नित्यं यत्र यत्रैव गच्छति तत्र दत्तात् लाभश्च विजयः सार्वगामिकः यं यं चिन्तयति एकं तत्त्वं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्तते भूतले पुमान् निर्भयो जायते मध्य सङ्ग्रामेषु पराजितः त्रैलोक्ये तु भवेत् पूजा कपचेनावृतः पुमान् इदं तु देव्या कपचं देवानां दुर्लभं यत्र ते प्रयतो नित्यं द्विजन्दं सत्ययान्तः दैवी कला भवेत् तस्य त्रैलोक्ये च पराजितः जीवेद्वर्षचन्द्राक्रमपविर्चुकोर्जितः नश्यन्ति व्याधिगस्सर्वे लोटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचारानि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराज्ञे च रात्रैव जलजाश्रोपदेशिकाः सजाकलजामाला भागिनी जागिनी तदा अन्तरिक्षचराघोरा भागिन्यश्च महाबलाः ग्रामभूतपिशाचाक्ष इक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्ननिर्भवेद्राज्ञस्तेज वृद्धिकरं परं यजते वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तशतीं चण्डीं कृत्वा तपोवचं पुरा
देव्या कवचं संपूर्णं अधार्कला स्तोत्रं ओम मस्य श्री मरकला स्तोत्र महामंत्रस्य विष्णु ऋषि मनुष्यु छंद श्री महालक्ष्मी देवता श्री जगदंबा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोग ओम नमश्चंडिकायै मार्कंडेय उवाच ओम जयंती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवाधात्री स्वाहा तदा नमोस्तुते जय त्वं देवी चामुंडे जय भूतार्धहारिणी जय सर्वगते देवी कालरात्रे नमोस्तुते मधुकैटव पिद्रावि विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विजोदेहि महिषासुरनर्तिनी भक्तानामृते नमः रूपं देहि जयं देहि यशो देहि द्विजोदेहि रक्तबीजवदे देवी चण्डमण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विजोदेहि शुम्भस्तेव निशुम्भस्य धूम्राक्षतमञ्जनी रूपं देहि जयं देहि यशो देहि द्विजोदेहि ేహి విదేహి కళ్యాణం విదేహి పరమాంద్రియం రూపం దేహి జయంతేహి యశో దేహి ద్విజోదేహి సురాసుర శిరోరత్న నిర్గుష్ట చరణేంబికే రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి విద్యావంతం లక్ష్మీవంతం యశస్వంతం జనం గురు రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి ప్రదండ దైత దర్పగ్నే చండికే ప్రణతాయమే రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి చతుర్భదే చతుర్భక్త దంతుదే పరమేశ్వరి రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి కృష్ణేన సంతతా దేవి శస్త్రుద్భక్తాంబికే రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి హిమాచల సుదానాథ సంతతే పరమేశ్వరి రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి ఇంద్రాణీభావ పూజితే పరమేశ్వరి రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి దేవి ప్రచండ దోర్దండ దేత ధర్మ విరాజని రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి దేవి భక్త జనోత్థామ దత్తానందోదయంబికే రూపం దేహి జయం దేహి యశో దేహి ద్విజోదేహి పత్ని మనోరమాం దేవి మనోవృత్తానుసారిణి తారిణీ స్వర్గ సంసార సాగర చక్రోద్భవాం ఇదం స్తోత్రం పఠిత్వా తు మహాస్తోత్రం పఠే నరః సదు సప్తశతీం సంఖ్యా వరమాప్నోతి సంపదాం ఓం ఇది దేవ్యార్ఘలా స్తోత్రం సంపూర్ణం అస్య శ్రీ అధ కీలకం ఓం అస్య శ్రీ కీలక మంత్రస్య శివ ఋషి అనుష్ఠుప్ ఛందః శ్రీ మహాసరస్వతీ దేవత శ్రీ జగదంబా ప్రీత్యర్థే సప్తశతీ పాఠాంగత్వేన జపే వినియోగ ఓం నమశ్చండికాయై మార్కండేయ ఉవాచ ఓం విష్ణుజ్ఞాన దేహాయ వీతిచక్షుషే శ్రేయ ప్రాప్తి నిమిత్తాయ నమః స్తోమార్థధారిణే సర్వమేదం జానీయ మంత్రాణామ వికీలకం సోపిక్షేమం వాప్నోతి సతతం జాతు తత్తరః సిద్ధ్యంత చాటనాధీని వస్తువులు సకనాన్యవి ఏదైనా సుభదాం దేవి స్తోత్రమాత్రేణ సిద్ధ్యతి నమంత్రోణౌషధం తత్ర నికించిదభివిద్యతే వినా జాప్యం సిద్ధ్యత సర్వమచ్చాటనాదికం సమగ్రాణ్యం సిద్ధ్యంతి లోక సంకామాంభరః కృత్వా నిమంత్రయామాస సర్వమేవ విధం శుభం స్తోత్రం వైచండికాయాస్తు కచ్చత్తకుంచంతకారతః సమాప్తిర్న చ పుణ్యస్య తాం యదావన్యంత్రణాం సోపిక్షేమమవాప్నోతి సర్వమేవం న సంశయః కృష్ణాయాం వా చతుర్దశ్యాం నవమ్యాం వా సమాహితః తదాది ప్రతికృష్ణాది నాదేశా ప్రసీదతి ఇత్తం రూపేణ కీలేన మహాదేవేన కీలితం యోనిష్కీలాం విదాయైనాం నిత్యం జపటి సంస్కృతం ససిద్ధస్థగణస్థోపి గంధర్వోజాయతే నరః న చైవాప్యట తస్తస్య ద్వయం పాపీ జాయతే నాపమృత్యుమచోయాతి మృత మోక్షమవాప్నుయాత్ జ్ఞాత్వా ప్రారబ్ధ కుర్వీత న కుర్బానో వినశ్యతి
ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यदेवदैः सौभाग्यादि चेत् किञ्चित् दृश्यते अनुरणाजने तत्सर्वं तत्प्रसादेन तेन जापमिदं शुभं शनैः सुजाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुचकैः भवेत्येव समग्रापि तदप्रारम्भमेव तत् ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परोमोक्षः श्रूयते सानति किञ्चनैः ॐ देव्याख्यलकं सम्पूर्णम् अददन्त्रोत्तररात्रि सूक्तम् ॐ विश्वेश्वरीं जगत्तात्रीं श्रीसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां प्रेजसप्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वशत्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रासिता नित्या यानिचार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वये तद्धार्यते विश्वं त्वये तत्सृज्यते जगत् त्वये तत्पाल्यते देवी त्वमच्छन्ते च सर्वदा विश्वशौचस्य रूपा त्वं स्थितिरूपादपालने तदा संवृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महाश्री प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रमहारात्रमोहरात्रिष्टदारुणा त्वं श्री त्वमीश्वरी त्वं हि सम्बुद्धिर्बोधलक्षणा लज्जापृष्टिस्तदातुश्चित्त्वं चाधिष्ठान्तिरेव च रघिणी शूलिनी घोरा गदिनी चक्रिणी तदा शङ्किनी चापि नीपाना भुषिण्डी परिगायिता सौम्या सौम्यतराशेषा सौम्ये व्यक्तसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् त्वस्तु चतुसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिस्तात्त्वं किं स्तूयसे तदा यया त्वया जगत्त्रस्ता जगत्पादित्यो जगत् सोऽपि निद्रावतं नीतः कत्वां चोतुमहेश्वरः विष्णुश्चरीरगणः ईशान एव च कार्यदास्तो यतो दत्तां यस्तो ध्वजमान् भवेत् सात्वमित्थं प्रभावैस्तैर्दारेर्देवसंस्कृता नो हयैतो दुरादर्शोऽसुरो मधुकैटपौ प्रभोजन्तु जगत्स्वामी नियतामच्युतो लघु बोधश्चक्रे तामस्यान्तमेतो महासुरौ इति तन्त्रोत्तरनाथ सूक्तम् जपम्
प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री चन्दः नन्दा शक्तिः रक्तरञ्जिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ॐ चक्रम् चापपरिघां चूलम् भुषुण्डीं शिरः सङ्गम् सन्दतीं करणीस्त्रिणयनाम् सर्वाङ्गभूषामृताम् नीलाक्ष्मद्युतिमाचमादृशकाम् सेवे महाकालिकाम् व्योमत्तौतुपिते हरौ कमलजौ हन्तुम् मदङ्गैटमम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्ण्यस्तोरितनयो योमनुत्पत्यते क्षमः विशामय तदुत्पत्तिम् विस्तराच्यतो मम महामायानुभावेन यथा मन्मन्तरादिवः तपभुव महाभाग्यस्तावर्ण्यस्तनयोरवेः स्वारोचिषेन्दरे पूर्वम् दैत्रवन्तमद्भवः सरसो नाम राजापोत्समस्ते क्षितिमण्डले तस्य पालय सम्यक् वचा पत्राणि पौरतान् भूवत्तत्र वोभोपाकोलावद्वंसिनस्तदा तस्य तैरपवद्यत्तमतिप्रबलदण्डिनः न्यूनैरपि तते युद्धे कोला विद्वंसिभिरचितः ततस्वपरमायातो नितिनेतादिवापवत् आक्रान्तस्य महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलिदुर्दर्शे धर्मलक्षद्रवाद्भिः कोशबलम् चापहृतम् तत्रापि स्वपरे ततः तदा मृगया व्याजेन तस्यामृतपोपतिः ऐटाग्यहयमारुत्या जगामगहनम् वनम् सदत्रात्रमुद्राक्षे द्विजपर्यसमेधसः दुरान्तस्वापदापीर्यम् मुनिनिश्चोपचापितम् तस्थोकञ्चित् सकालम् च मुनिनाथेन सत्कृतः इतश्चेतश्च वितरम् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र मम त्वाकृष्णचेतनः मत्पूर्वैपालितम् पूर्वम् मयम् हीनम् पुनम् हितत् मद्भर्तैतर्तर्वृत्ते धर्मतः पालितेन वा न जानेत प्रधानो मे स्वरहस्तेतमादमः मम वैरिव संयातकान्भोगानुपलप्स्यते हेममानुगता नित्यम् प्रसादतनभोजनैः अनुवृत्तम् जीवन्ते च कुर्वन्ति न महीपताम् असं यज्ञमशीलैस्ते कुर्वद्भिक्षततम् जयम् सञ्चितस्सोति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यश्च सुखम् चिन्तयामासपार्थिवः तत्र विप्रात्रमाव्याजे वैक्षमेकम् ददर्शतः सपृष्टस्येन कस्तम्बो हेतच्चागमनेत्रकः सजोगैव कस्मातम् दर्पणायिव लक्ष्यते विद्याकर्णवचस्तस्य भूपतेः प्रणयोदितम् प्रत्यवाच संवेश्य प्रश्नयापनतो नवम् वैश्यवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनाम् कले पुत्रधारे निरस्तस्य धनरोभादसादिभिः विहीनश्वतनैर्धारे पुत्रैराधाय मे धनम् वनमभ्याकृतो दुःखे निरस्तश्चात्तबन्धुभिः सोऽहम् न मे त्रिपुत्राणाम् कुशलाकुशलात्मिकाम् प्रवृत्तिम् च जनानाम् च धाराणाम् चात्र संस्थितः किन्न तेषाम् गृहे क्षेममक्षेमम् किन्नताम् कृताम् कदन्ते किञ्च तद्वृत्ता दुर्वृत्ता किं ते सुताः राजोवाच निरस्तो भवान् लब्धे पुत्रधारादिभिः तेष किम् भवतः स्नेहमनुमद्नादिमानसम् वैश्यवाच एवमेतत् जाप्राह भवान् अस्मद्यतम् वचः किम् करोमि न बध्नाति मम विष्णुरताम् मनः एतम् त्यज्ञवृत्तिदेहम् धनरुद्धै निराकृतः पतिस्वजनहार्दम् च हार्दद्वेषे मे मनः किमेतन्नापि जानामि जानन्नपि महामते यत्प्रेमत्राणम् चित्तम् विघ्नेषु विभन्धुषु तेषाम् कृते मे निःश्वासो धौर्मणस्यम् च जायते करोमि किम् यन्न मनस्तेषु प्रीतिषु निश्चरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रातम् मुनिन्तमुपस्थितौ समाधर्णाम वैश्योऽसौ सुखपार्थिवसत्तमः कृत्वा ततो यदान्याहम् यदार्हम् तेन संवितम् उपविष्टो कदा काश्चिच्चक्रतुर्वै सपार्थिवौ राजोवाच ृष्टमित्याम्येकम् वदस्व तत् दुःखायन्मे मनसः क्वचित्ताय तताम् विना मम त्वम् यत् राज्यस्य राज्यम् यच्छ किलेष्वपि ज्ञानतोऽपि राज्ञश्च किमे तन्मनि सत्तम अयम् च कृतः पुत्रे धारे दस्ते ददोचितः स्वदनेन तदत्यन्तस्तेजः ददाप्यते एवमेष तदाहम् च दावत्तत्यन्त दुःखितौ दुष्टदोषेऽपि विषये मम त्वाचित्तमानसौ तस्मिमेतन्महाभाग यन्मोहो ज्ञानिनोऽपि विवेकान्धस्य मूढता ऋषिर्वाच ज्ञानमस्य समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति दैवम् पृथक् पृथक् दिवान्ता प्राणिनः केचित् रात्रामन्ता सदा परे केचित् दिवा तदा रात्रौ प्राणिनः सृजतुश्रयः ज्ञानिनो मनुजा सत्यम् किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पथपक्षिमिकादयः ज्ञानम् ददन् मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् चेत्तेषाम् तुल्यमन्यस्ततो मयोः
दानिने ज्ञानेऽपि सत्पति पश्येतान् पतङ्गाश्रावतञ्जशो करमोच्चात्रतान् मोहान् पीड्यनामामभिक्षताम् मनुषामनुजाव्याघ्रातामिनाचाचतान् प्रति लोभात् प्रत्यपकाराय नन्वेतान् किं न पश्यसि तदापि मम तावर्ते मोहकर्ते निपातिताः महामायाप्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मया कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्वेशा तया सम्मोहते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हिंसा बलादाकृत्य मोहाय महामाया प्रयच्छति तया दुःसृजते दृश्यं जगते तच्छराचरम् तेजा प्रसन्ना वृणता नना भवति भक्तये ताभिभ्या परमामुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च देवधर्मेश्वरेश्वरी राजोवाच भगवन्ता देवी महामायेतियां भवान् भ्रमेति कथमुत्पन्ना सा कर्मा चास्त किन्दिज यत्र भावात् सा देवी यत्र उपाय सद्भवा तत्सर्वं श्रोतुमिच्छामि ततो ब्रह्मविदं वरा विशुर्वाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तदं तदापि तत्स मत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याभिधीयते योगनिद्रां यदा विश्वो जगते कार्यवीकृते आस्तेरजे च मुपचत् कल्पान् ते भगवान् प्रभुः तदा द्वारद्वरो घोरो विख्यातो मजखैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्मानमुद्यथो सनाभिकमले विष्णोजितो ब्रह्मा प्रजापतिः दुष्टाद्वारद्वरो चोग्रो भृतत्वञ्च जनार्दनम् दुष्टामयोगनिद्रान्तामेवाकृधय स्थितः विभोजनार्थाय हरे हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं संहारकारिणीं निद्रां भगवतीं विष्णो रचनां तेज